सुप्रभातं सर्वेभ्यः सर्वाभ्यश्च नमो नमः। नारायणीयं सप्तमः सर्गस्य दशमः श्लोकः। आताम्ब्रे चरणे विनम्र मथतं हस्तेन हस्ते स्पृशा बोधस्ते भविता न सर्ग विधिभिः बन्धोऽपि संजायते इत्याभाष्यगिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तौ समुदैरयस्स भगवान् उल्लासयोल्लाघतां सृष्टौ तं समुदैरयस्स भगवन् उल्लासयोल्लाघतां। भो देव, भवतः रक्तवर्णयोः पादारविन्दयोः विनयेन नमस्कृतं ब्रह्मदेवस्य करौ स्पर्शयित्वा मम सृष्टिस्वरूपं ज्ञास्यति। सृष्टिकार्ये निरतं भवन्तं सर्गविधिभिः बन्धोऽपि न सञ्जायते इति आश्वासनं भवता दत्तः। अपि च सृष्टिकार्यं कारयितुं भवान् ब्रह्मदेवस्य मनसि गौप्येन प्रवेशितः। ईदृशीम् अपरिमितं सामर्थ्ययुक्तः भो प्रभो, भवान् मम बन्धान् लघुकरोतु इति।